प्रिय भक्तों, आज हम आपके लिए एक दिव्य और शक्तिशाली मंत्र लाए हैं जो सभी 33 कोटि देवताओं के आशीर्वाद का आवाहन करता है। मंगल स्तोत्र एक प्राचीन और पवित्र मंत्र है जो ब्रह्मांड की ब्रह्मांडीय ऊर्जा के साथ गुथा हुआ है। कई लोग ऐसा मानते हैं कि हिंदू धर्म में 33 करोड़ देवता हैं, लेकिन वास्तव में 33 कोटि देवता हैं। कोटि शब्द का अर्थ प्रकार या श्रेणी से किया गया है। वेदों के अनुसार इन 33 देवताओं में 12 आदित्य, 11 रुद्र, 8 वसु शामिल हैं। 2 अश्विनी कुमार वे दिव्य ऊर्जाएं हैं जो ब्रह्मांड को नियंत्रित करती हैं। मंगल स्तोत्र हमारे मन, शरीर और आत्मा को दैवीय शक्तियों के साथ जोड़ता है, समृद्धि, सुरक्षा, शांति लाता है। इस मंत्र का प्रतिदिन जाप करने से सभी नकारात्मकता दूर होती है और आपका जीवन दैवीय कृपा से भर जाता है। 33 कोटि देवताओं की दिव्य ऊर्जाएं आपके जीवन को स्वस्थ, धन और खुशी का आशीर्वाद देंगे। इसी कामना के साथ अब जाप आरंभ करते हैं। ॐ श्री परमात्मने नमः। गणाधिपो भानु शशिधरासुतो बुधो गुरुर्भार्गव सूर्यनन्दनः राहुश्च केतुश्च परमं नवगृहा कुर्वन्तु वः पूर्णमनोरथं सदा। उपेन्द्र इन्द्रो वरुणो हुतासनस्त्रिविक्रमो भानु सखश्चतुर्भुजः गन्धर्वयक्षोरगसिद्धचारणः कुर्वन्तु वः पूर्णमनोरथं सदा। नलो दधिचि सग्रह पुरूरवासा कुन्तलेयो भरतो धनञ्जयः रामत्रयं वैनबली युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा। मनोरमरिचिरभृगु दक्ष नारदः पाराशरो व्यासवसिष्ठ भार्गवः वाल्मीकि कुम्भोद्भव गर्ग गौतमः कुर्वन्तु वः पूर्णमनोरथं सदा। रम्भा सची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितिश्च रुक्मिणी कुर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा। गङ्गा च क्षिप्रा यमुना सरस्वती गोदावरी नेत्रवती च नर्मदा सा चन्द्रभागा वरुणा त्वसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा। तुङ्गप्रभासो गुरुचक्रपुष्करं गया विमुक्ता बदरी वटेश्वरः केदारपम्पा सरश्च नमिषं कुर्वन्तु वः पूर्णमनोरथं सदा। शङ्खश्च दुर्वासितपत्रचामरं मणिप्रदीपो पररत्नकञ्चनं सम्पूर्णकुम्भः सुहृतो हुतासनः कुर्वन्तु वः पूर्णमनोरथं सदा। प्रयाणकाले यदि वा सुमङ्गले प्रभातकाले च नृपाभिषेचने धर्मार्थकामाय जयाय भाषित व्यासेन कुर्यातु मनोरथं हि तत्। ॐ इति श्री व्यासकृतं मङ्गलस्तोत्रं मनोरथाष्टकं श्री परमात्मने चरण अर्पणम् अस्तु। ॐ श्री परमात्मने नमः। गणाधिपो भानु शशिधरासुतो बुधो गुरुर्भार्गव सूर्यनन्दनः राहुश्च केतुश्च परमं नवगृहा कुर्वन्तु वः पूर्णमनोरथं सदा। उपेन्द्र इन्द्रो वरुणो हुतासनस्त्रिविक्रमो भानु सखश्चतुर्भुजः गन्धर्वयक्षोरगसिद्धचारणः कुर्वन्तु वः पूर्णमनोरथं सदा। नलो दधिचि सग्रह पुरूरवासा कुन्तलेयो भरतो धनञ्जयः। रामत्रयं वैन बलि युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा। मनोरमरिचिरभृगु दक्ष नारदः पाराशरो व्यास वसिष्ठ भार्गवः। वाल्मीकि कुम्भोद्भव गर्ग गौतमः कुर्वन्तु वः पूर्णमनोरथं सदा। रम्भा सची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितिश्च रुक्मिणी। कुर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा। गङ्गा च क्षिप्रा यमुना सरस्वती गोदावरी नेत्रवती च नर्मदा। सा चन्द्रभागा वरुणा त्वसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा। तुङ्गप्रभासो गुरुचक्रपुष्करं गया विमुक्ता बदरी वटेश्वरः। केदारपम्पा सरश्च नमिषं कुर्वन्तु वः पूर्णमनोरथं सदा। शङ्खश्च दुर्वासितपत्रचामरं मणिप्रदीपो वररत्नकञ्चनम्। सम्पूर्णकुम्भः सुहृतो हुतासनः कुर्वन्तु वः पूर्णमनोरथं सदा। प्रयाणकाले यदि वा सुमङ्गले प्रभातकाले च नृपाभिषेचने। धर्मार्थकामाय जयाय भाषित व्यासेन कुर्यातु मनोरथं हि तत्। ॐ इति श्रीव्यासकृतं मङ्गलस्तोत्रं मनोरथाष्टकं श्रीपरमात्मने चरण अर्पणम् अस्तु। ॐ श्रीपरमात्मने नमः। गणाधिपो भानु शशिधरासुतो बुधो गुरुर्भार्गव सूर्यनन्दनः। राहुश्च केतुश्च परमं नवगृहा कुर्वन्तु वः पूर्णमनोरथं सदा। उपेन्द्र इन्द्रो वरुणो हुतासनस्त्रिविक्रमो भानु सखश्चतुर्भुजः। गन्धर्वयक्षोरगसिद्धचारणः कुर्वन्तु वः पूर्णमनोरथं सदा। नलो दधिचि सग्रह पुरूरवासा कुन्तलेयो भरतो धनञ्जयः। रामत्रयं वैन बलि युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा। मनोरमरिचिरभृगु दक्ष नारदः पाराशरो व्यास वसिष्ठ भार्गवः। वाल्मीकि कुम्भोद्भव गर्ग गौतमः कुर्वन्तु वः पूर्णमनोरथं सदा। रम्भा सची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितिश्च रुक्मिणी। कुर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा। गङ्गा च क्षिप्रा यमुना सरस्वती गोदावरी नेत्रवती च नर्मदा। सा चन्द्रभागा वरुणा त्वसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा। तुङ्गप्रभासो गुरुचक्रपुष्करं गया विमुक्ता बदरी वटेश्वरः। केदारपम्पा सरश्च नमिषं कुर्वन्तु वः पूर्णमनोरथं सदा। शङ्खश्च दुर्वासितपत्रचामरं मणिप्रदीपो वररत्नकञ्चनम्। सम्पूर्णकुम्भः सुहृतो हुतासनः कुर्वन्तु वः पूर्णमनोरथं सदा। प्रयाणकाले यदि वा सुमङ्गले प्रभातकाले च नृपाभिषेचने। धर्मार्थकामाय जयाय भाषित व्यासेन कुर्यातु मनोरथं हि तत्। ॐ इति श्रीव्यासकृतं मङ्गलस्तोत्रं मनोरथाष्टकं। श्री परमात्मने चरण अर्पणम् अस्तु। ॐ श्री परमात्मने नमः। गणाधिपो भानु शशिधरा सुतो बुधो गुरुर्भार्गव सूर्य नन्दनः राहुश्च केतुश्च परमं नवगृहा कुर्वन्तु वः पूर्णमनोरथं सदा। उपेन्द्र इन्द्रो वरुणो हुतासनस्त्रिविक्रमो भानु सखश्चतुर्भुजः गन्धर्वयक्षोरगसिद्धचारणः कुर्वन्तु वः पूर्णमनोरथं सदा। नलो दधिचि सग्रह पुरूरवासा कुन्तलेयो भरतो धनञ्जयः रामत्रयं वैनबली युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा। मनोरमरिचिरभृगु दक्ष नारदः पाराशरो व्यासवसिष्ठ भार्गवः वाल्मीकि कुम्भोद्भव गर्ग गौतमः कुर्वन्तु वः पूर्णमनोरथं सदा। रम्भा सची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितिश्च रुक्मिणी कुर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा। गंगा च क्षिप्रा यमुना सरस्वती गोदावरी नेत्रवती च नर्मदा सा चन्द्रभागा वरुणा त्वसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा। तुङ्गप्रभासो गुरुचक्रपुष्करं गया विमुक्ता बदरी वटेश्वरः केदार पम्पा सरश्च नमिषं कुर्वन्तु वः पूर्णमनोरथं सदा। शङ्खश्च दुर्वासितपत्रचामरं मणिप्रदीपो पररत्नकञ्चनं सम्पूर्णकुम्भः सुहृतो हुतासनः कुर्वन्तु वः पूर्णमनोरथं सदा। प्रयाणकाले यदि वा सुमङ्गले प्रभातकाले च नृपाभिषेचने धर्मार्थकामाय जयाय भाषित व्यासेन कुर्यातु मनोरथं हि तत्। ॐ इति श्री व्यासकृतं मङ्गलस्तोत्रं मनोरथाष्टकं श्री परमात्मने चरण अर्पणम् अस्तु। ॐ श्री परमात्मने नमः। गणाधिपो भानु शशिधरा सुतो बुधो गुरुर्भार्गव सूर्य नन्दनः राहुश्च केतुश्च परमं नवगृहा कुर्वन्तु वः पूर्णमनोरथं सदा। उपेन्द्र इन्द्रो वरुणो हुतासनस्त्रिविक्रमो भानु सखश्चतुर्भुजः गन्धर्वयक्षोरगसिद्धचारणः कुर्वन्तु वः पूर्णमनोरथं सदा। नलो दधिचि सग्रह पुरूरवासा कुन्तलेयो भरतो धनञ्जयः रामत्रयं वैनबली युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा। मनोरमरिचिरभृगु दक्ष नारदः पाराशरो व्यासवसिष्ठ भार्गवः वाल्मीकि कुम्भोद्भव गर्ग गौतमः कुर्वन्तु वः पूर्णमनोरथं सदा। रम्भा सची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितिश्च रुक्मिणी कुर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा। गंगा च क्षिप्रा यमुना सरस्वती गोदावरी नेत्रवती च नर्मदा सा चन्द्रभागा वरुणा त्वसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा। तुङ्गप्रभासो गुरुचक्रपुष्करं गया विमुक्ता बदरी वटेश्वरः। केदारपम्पा सरश्च नमिषं कुर्वन्तु वः पूर्णमनोरथं सदा। शङ्खश्च दुर्वासितपत्रचामरं मणिप्रदीपो वररत्नकञ्चनम् सम्पूर्णकुम्भः सुहृतो हुतासनः कुर्वन्तु वः पूर्णमनोरथं सदा। प्रयाणकाले यदि वा सुमङ्गले प्रभातकाले च नृपाभिषेचने धर्मार्थकामाय जयाय भाषित व्यासेन कुर्यातु मनोरथं हि तत्। ॐ इति श्री व्यासकृतं मङ्गलस्तोत्रं मनोरथाष्टकं श्री परमात्मने चरण अर्पणम् अस्तु। ॐ श्री परमात्मने नमः। गणाधिपो भानु शशिधरासुतो बुधो गुरुर्भार्गव सूर्यनन्दनः राहुश्च केतुश्च परमं नवगृहा कुर्वन्तु वः पूर्णमनोरथं सदा। उपेन्द्र इन्द्रो वरुणो हुतासनस्त्रिविक्रमो भानु सखश्चतुर्भुजः गन्धर्वयक्षोरगसिद्धचारणः कुर्वन्तु वः पूर्णमनोरथं सदा। नलो दधिचि सग्रह पुरूरवासा कुन्तलेयो भरतो धनञ्जयः रामत्रयं वैन बलि युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा। मनोरमरिचिरभृगु दक्ष नारदः पाराशरो व्यासवसिष्ठ भार्गवः वाल्मीकि कुम्भोद्भव गर्ग गौतमः कुर्वन्तु वः पूर्णमनोरथं सदा। रम्भा सची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितिश्च रुक्मिणी कुर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा। गङ्गा च क्षिप्रा यमुना सरस्वती गोदावरी नेत्रवती च नर्मदा सा चन्द्रभागा वरुणा त्वसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा। तुङ्गप्रभासो गुरुचक्रपुष्करं गया विमुक्ता बदरी वटेश्वरः केदारपम्पा सरश्च नमिषं कुर्वन्तु वः पूर्णमनोरथं सदा। शङ्खश्च दुर्वासितपत्रचामरं मणिप्रदीपो वररत्नकञ्चनम् सम्पूर्णकुम्भः सुहृतो हुतासनः कुर्वन्तु वः पूर्णमनोरथं सदा। प्रयाणकाले यदि वा सुमङ्गले प्रभातकाले च नृपाभिषेचने धर्मार्थकामाय जयाय भाषित व्यासेन कुर्यातु मनोरथं हि तत्। ॐ इति श्री व्यासकृतं मङ्गलस्तोत्रं मनोरथाष्टकं श्री परमात्मने चरण अर्पणम् अस्तु। ॐ श्री परमात्मने नमः। गणाधिपो भानु शशिधरासुतो बुधो गुरुर्भार्गव सूर्यनन्दनः राहुश्च केतुश्च परमं नवगृहा कुर्वन्तु वः पूर्णमनोरथं सदा। उपेन्द्र इन्द्रो वरुणो हुतासनस्त्रिविक्रमो भानु सखश्चतुर्भुजः गन्धर्वयक्षोरगसिद्धचारणः कुर्वन्तु वः पूर्णमनोरथं सदा। नलो दधिचि सग्रह पुरूरवासा कुन्तलेयो भरतो धनञ्जयः रामत्रयं वैन बलि युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा। मनोरमरिचिरभृगु दक्ष नारदः पाराशरो व्यासवसिष्ठ भार्गवः। वाल्मीकि कुम्भोद भव गर्ग गौतमः कुर्वन्तु वः पूर्णमनोरथं सदा। रम्भा सची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितिश्च रुक्मिणी। कुर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा। गङ्गा च क्षिप्रा यमुना सरस्वती गोदावरी नेत्रवती च नर्मदा। सा चन्द्रभागा वरुणा त्वसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा। तुङ्गप्रवासो गुरुचक्रपुष्करं गया विमुक्ता बदरी वटेश्वरः। केदारपम्पा सरश्च नमिषं कुर्वन्तु वः पूर्णमनोरथं सदा। शङ्खश्च दुर्वासितपत्रचामरं मणिप्रदीपो वररत्नकञ्चनम्। सम्पूर्णकुम्भः सुहृतो हुतासनः कुर्वन्तु वः पूर्णमनोरथं सदा। प्रयाणकाले यदि वा सुमङ्गले प्रभातकाले च नृपाभिषेचने धर्मार्थकामाय जयाय भाषित व्यासेन कुर्यातु मनोरथं हि तत्। ॐ इति श्रीव्यासकृतं मङ्गलस्तोत्रं मनोरथाष्टकं श्री परमात्मने चरण अर्पणम् अस्तु।